श्रीहरे नमः। षष्ठस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच निवृत्तिमार्गकथितः। आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा गायत संस्कृतिः। प्रवृत्तिलक्षणश्चैव त्रैगुण्यविषयो मुनेः योऽसावलीन प्रकृतेः गुणसर्गः पुनः पुनः। अधर्मलक्षणानां नरकास्तानुवर्णिताः मन्वन्तरश्च व्याख्यातः अभ्यास्वायम्बुवोदितः। प्रियव्रतोत्थानपदोः वंशः तच्चरितानि च दीपवृषसमुद्राद्रिनद्युद्यानवनस्पतीनि धरामण्डलसंस्थानम् भागलक्षणमानतः ज्योतिषाम् विवराणाम् च यथेदम् असृजब्दिदुः। अधुनेकमहापाक यथैव नरकान्नरः नानोग्रयातनाम् नेजा तन्ने व्याख्यातुमर्हसि। श्रीसुगौ वाचेम् न चेदिघैवापतितिम् यथाम् गतः कृतस्य कुर्यान्मन उक्तिपाणिभिः ध्रुवम् स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतः स्तिग्मजातनाः। तस्मात् पुरैवास्ति ह पापनिष्कृतौ एतेत मृत्युः अभिपद्यतात्मनाम् दोषस्य दृष्ट्वा गुरुलाघवम् यथा विषच्चिकीर्षेतरुचाम् निदानवित्। राजोवाचे दृष्टश्रुताभ्याम् यत्पापम् दानन्नप्यात्मनोहितम् करोति भूयो विवशः प्रायश्चित्तमथो कथम् क्वचि निवर्तते भद्रात् क्वचिच्चरविदत् पुनः प्रायश्चित्तमतोपार्थम् मन्ये कुञ्जरसौजवत्। श्रीसुक उवाचे कर्मणा कर्मनिर्हारः न ह्यात्यम् विगयिष्यति अविद्वदधिकारित्वात् प्रागश्चित्तम् विमर्शनम् नाष्टतः पथ्यमेवान्यम् व्याधयो अभिभवन्ति। एवम् निजमहृद्राजन्मे शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण समेन च जपेन च त्यागेन सत्यशौचाभ्याम् यमेन नियमेन च देहवाग्बुद्धिजम् धीराः धर्मज्ञा श्रद्धयान्विताः क्षिपम् त्यघम् महदपि वेणुगुल्मम् निवानलः केचित् केवलया भक्त्या वासुदेवपरायणाः अघम् धुर्वन्ति कार्श्रेण नीकारमिव भास्करः न वता शखवान् राजन् पूजेत तप आदिभिः यथा कृष्णार्पितप्राणः तत्पूरुषनिषेवजाम् सध्रीचीनोऽयम् लोके पन्थाः क्षेमो अगुतोभयः सुशीलाः साधवो यत्र नारायणपरायणाः प्रागश्चित्तानि चीर्णानि नारायणपराङ्मुखम् न निष्पुणन्ति राजेन्द्रे सुराकुन्दमिवापगाः सकृन्मनःकृष्णपदारविन्दयोः निवेशितम् तद्गुणरागियैरिह न तेजमम् पासभृतश्च तद्भटान् स्वप्नेऽपि पश्यम् दिहि चीर्णनिष्कृताः। अत्र चोदाहरन्तीमम् इतिहासम् पुरातनम् दूतानाम् विष्णुयमयोः संवादस्थम् निबोधमे कान्यभुज्ये द्विजः कश्चित् दासीपतिरजामिळः नाम्ना नष्टसदाचारो दास्या संसर्गदूषितः वन्द्यक्षकैतवैश्चौर्यैः गर्हिताम् वृत्तिमास्थितः बिभ्रत्कुटुम्बमसतिः यातयामास देहिनः। एवम् निवसतस्तस्य लालयानस्य तत्सुतानि कालोऽयमत्यगान् कालोत्यगान् महान् राजन् अष्टाशीत्यायुषः समाः तस्य प्रविगतः पुत्राः दश तेषाम् तु यौवमः बालो नारायणो नाम्ना पित्रोस्ते दयितो वृषम् स बद्धहृदयस्तस्मिन् अर्भके कलभाषिणी निरीक्षमाणस्तल्लीलाम् मुमुदेः जरठो वृषम् भुञ्जानः प्रपिबन् खादन् बालकः स्नेहजम् धृतः भोजयन् पाकयन्मूढो न वेदागतमन्तकम् सदेवम् वर्तमानोऽज्ञः मृत्युकालगुपस्थिति मतिम् चकारतनयेः बाले नारायणाह्वये स पादहस्तान् स्त्रीम् दृष्ट्वा पुरुषान् पृषदारुणान् वक्रतुण्डान् ऊर्ध्वरो मनः आत्मानम् नेतुमागतान् दूरे क्रीडनकासक्तम् पुत्रम् नारायणाह्वयम् प्लावितेन स्वरेणोच्चैः आजुहावाकुलेन्द्रियः निशम्य मृजमाणस्य ब्रुवतो हरिकीर्तनम् भर्तुर्नाम महाराजे पार्षदाः सहसा पतम् विकर्षतोऽन्तर्हृदयात् दासीपतिमजाबिलम् यमप्रेष्यहम् विष्णुदूताः वारयामासु रोजसाम् ऊचुर्निषेधितास्तांस्ते वैवस्वतपुरःसराः केयूयम् प्रतिषेब्धारः धर्मराजस्य शासनम् कस्य वा कुत आयाताः कस्मादस्य निषेधते किम् देवा गुपदेवा वा यूयम् किम् सिद्धसप्तमाः
सर्वे पद्मफला साक्षा सीदकौशेयवासदः किरीटिन कुंडलिनः लसत्पुष्करमालिनः सर्वे च नूतनवयसः सर्वे चारु चतुर्भुजाः धनुर्निषंगासि गदा शंखचक्रांबुजश्रियः दिशो वितिमिरालोकाः कुर्वन्तः स्वेन रोचिषा किमर्थं धर्मपालस्ये किंकरां नो निषेधते। श्रीसुक उवाचे इत्युक्ते यमदूतैस्तैः वासुदेवोक्तकारिणः तान् प्रत्यूचुः प्रहस्येदं मेघनिधिरातया गिरा विष्णुदूतावोचुः यूयं वै धर्मराजस्येन् यदि निर्देशकारिणः ब्रूतधर्मस्य नस्तत्त्वं यच्चे धर्मस्य लक्षणं कथं स्थिति ध्रियते दण्डः किं वास्ये स्थानमीप्सितं दण्ड्या किं कारिणः सर्वे आहोस्विदे कवचिं नृणाम्। यमदूतावोचुः वेद प्रणिहितो धर्मो चधर्मस्तब्धिपनियजः वेदो नारायणः साक्षात् स्वजं भूरिति शुश्रुमे येन स्वधाम्यमी भावाम् रजस्तत्त्वतमोमयाः गुणनामक्रियारूपैः विभाव्यं ते यथा तथम् सूर्योऽग्निः खं मरुद्गावः सोमः सन्ध्यागणीरिचः कं कुः कालो धर्मजिति एते दैह्यस्य साक्षिणः एतैरधर्मो विज्ञातः स्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमनुहन्ति कारिणः संभवं दिहि भद्राणि विपरीतानि चानघाः कारिणां गुणसङ्गोऽस्ति देहवान्नश्च कर्मकृतिं येन यावान् यथा धर्मो धर्मो वेगसमीहितः सदेव तत्फलं भुङ्क्ते तथा तावदमुत्र वै यथेकदेवप्रवरः त्रैविध्यमुपलभ्यते भूतेषु गुणवैचित्र्यात् तथा न्यत्रानुमीयते वर्तमानोऽन्यजोः कालः गुणाभिज्ञापको यथा एवं जन्मान्यजो रे त्वन्यजत् धर्माधर्मनिदर्शनम् मनसैव पुरे देवः पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवानजः यथाज्ञस्तमसा युक्तः उपास्ते व्यक्तमेभिः न वेद पूर्वमपरं नष्टजन्मस्मृतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदाथ पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तवशोऽश्नुते। यदेतद् षोडशकलं तदेतत् षोडशकलं लिङ्गं शक्तित्रयं महत् दत्तेनु संस्कृतिं पुंसि हर्षशोकभयार्तिदम् भयार्तिदां देह्यज्ञो अजितषड्वर्गः नेच्छन् कर्माणि कार्यते कोशकालजीवात्मानं कर्मणाच्छाद्यमुह्यति न हि कश्चित् क्षणमपि धातुतिष्ठप्यकर्म कृतिं कार्यते ह्यवतः कर्म गुणैः स्वाभाविकैर्बलात् लब्धा निमित्तमव्यक्तं व्यक्ताव्यक्तं भवत्युते। यथा योनि यथा बीजं स्वभावेन बलीयसा एष प्रकृतिसङ्गेन पुरुषस्य विपर्ययः आसीत् सदेव न चिरात् बीजसङ्गाद् विलीयते अजं हि श्रुतसम्पन्नः शीलवृत्तगुणालयः धृतव्रतो मृदुर्दन्तः सत्यवान् मन्त्रविच्छुजिः गुणं गुर्व्यज्ञातिथिवृद्धानां शुश्रूषुर्निरहङ्कृतः सर्वभूतसुहृत्साधुः मितवागनसूयकः एकदासौ वनं यातः पितृसन्देशकृद्विजः आदाय तत आवृत्तः फलपुष्पसमित्कुशान् ददर्श काबिनं कञ्चित् शूद्रं सह बुधिष्यजा पीत्वा च मधुमैदेयं मदाकूर्णितनेत्रजा मत्तजा विश्लथन्नेव्या व्यपेतं निरपत्रपं क्रीडन्तमनुगायन्तं हसन्तमनयान्दिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगामहृच्छयवसं सहसैव विमोहितः स्तम्भयन्नात्मनात्मानं यावत्सत्त्वं यथाश्रुतं नखसाकसमाधातुं मनोमदनवेदितं तन्निमित्तस्मरव्याजग्रहग्रस्तो विचेदनः तामेव मनसाध्यायन् स्वधर्माद्विरदामहे तामेव तोषयापास पित्रेणार्थेण यावता ग्राम्यैर्मनोरमैः कामैः प्रसीदेद यथा तथा विप्रां सभार्यामप्रौढां कुले महति लम्भितां विषदज्जाचिरात् पापः स्वैरिण्यापाङ्गविद्धतीः इतस्ततस्तोपनिन्ये न्यायतो न्यायतो धनं बभारास्या कुटुम्बिन्या कुटुम्बं नन्दधीरजम् एतसौ शास्त्रमुल्लङ्घ्य स्वैरचार्यार्यगरीतः अवर्तते चिरं कालम् अघायुः अशुचिर्मलात् एत तत एनं दण्डपाणिः सकाशं कृतगिल्बिषम्
नेष्यामोकृतनिर्वेशं यत्र दण्डेन शुध्यतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिलोपाख्याने प्रथमोऽध्यायः श्रीहरये नमः।